ಶ್ರೀ ವಿಷ್ಣುಸ್ತೋತ್ರಗಳಲ್ಲಿ ಶ್ರೀ ಗರುಡದಂಡಕೇಂಕಟನಾಥಾರ್ಯ ಕವಿತಿಕೇಸರೀ ವೇದಾರ್ಯವ್ಯೋ ಮೇ ಸನ್ನಿಧತ್ತಂ ಸಹೃದಿ ನಮಃ ಪನ್ನಗನದ್ದಾಯ ವೈಕುಂಠವಶವರ್ತಿ ಶುತಿ ಸಿಂಧುಸುಧೋತ್ಪಾದಮಂದರ ಗರುತ್ಮತೆ गरुडमखिलवेदनीढादिरूढम् दुषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठिकृतस्कन्दमीडे स्वनीडा गतिप्रीतरुद्रासुकीर्तिस्तनाभोगाढोपगूढम् कल्पविष्पार्यमाणस्पटावाटिका रत्नरोचिश्चटाराजिनीराजितं कान्तिकल्लोलिनीराजितम् जयगरुडसुपर्णधर्वीकराहारदेवाधिपाहारहारिन्दिवौकस्पति क्षिप्तदम्भोलिधाराकिणाकल्पकल्पान्तवातूलकल्पोदयानल्पवीरायितोऽद्यचमत्कारदैत्यारिजैत्रध्वजारोहनिर्धारितोत्कर्ष सङ्कर्षनात्मन् गरुत्मन् मरुत्पञ्चकाधीशसत्यादिमूर्तेन कश्चित् समस्ते नमस्ते पुनस्ते नमः नम इदमजहत् सपर्यायपर्याय निर्यातपक्षानिलास्फालनोद्वालपादोऽतिवीची च पेटाहतागाध पातालभाङ्कारसङ्क्रुद्धनागेन्द्रपीडाश्रुणीभावबास्वन्नकश्रेणये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिणे द्रंष्ट्राय तुभ्यमध्यात्मविद्या विधेया विधेया भवद्धास्यमापादयेथा दयेथाश्च मे मनुरनुगतपक्षिवक्त्रस्फुरत्ताककस्तावकश्चित्रभानुप्रियाशेखरस्त्राय ताम् न स्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलद्वेषि दर्पज्वलद्वालखिल्यप्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुं जगन्मूलकन्दे मुकुन्दे महानन्ददोग्निं ददीथा कामहीनामहीनामहीनान्तका शक्तिं षद्गणचरणो नरपरिपाटीनवीनगुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम् विचित्रसिद्धिदहासोऽयं वेङ्कटेशविपश्चिता गरुड्वजतोषाय गीतो गरुडदण्डकः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहावेशिकाय नमः इति श्रीगरुडदण्डकम्